अष्टांग हृदय सूत्र स्थाने एकोनविंश अध्याय वस्ति विधि अध्याय अथातो वस्ति विधि अध्याय व्याख्यास्यामः इतिहास्माहु आत्रयादयो महर्षयः वातोल्बणेषु दोषेषु वाते वा वस्तिरिष्यते उपक्रमाणं सर्वेषां सोग्रणी स्त्रिविधस्तु सः निरुहोन्वासनं वस्तिरुत्तरः तेन साधयेत् गुल्मानाः खुडप्लीह शुद्धातिसारशूलिनः जीर्णज्वर प्रतिष्याय शुक्रानीलमलग्रहान् वर्ध्माश्मरीरजो नाशान् दारुणश्चानिलामयान् अनास्थाप्यास्त्वति स्निग्धः क्षतोरस्को भृशङ्कृशः आमातिसारीवमिमान् संशुद्धो दत्तनावनः श्वासकासप्रसेकार्थो हिद्माद्मानाल्पवह्नयः शूनपायुः कृताहारो बद्धछिद्रोदकोदरी कुष्ठी च मधुमेही च मासान् सप्त च गर्भिणी आस्थाप्य एव चान्वास्या विशेषादतिवह्नयः रुक्षः केवलवातार्तः नानुवास्यास्त एव च येन स्थाप्यास्तथा पाण्डु कामलामेह पीनसः निरन्नप्लीह विड्भेदी गुरुकोष्ठकफोदरः अभिषन्दीभृशस्थूल कृमिकोष्ठाढ्यमारुतः पीते विषेगरे पच्याम् श्लीपदीगलगण्डवान् तयोस्तु नेत्रं हेमादी धातुदार्वस्थिवेणुजम् गोपुच्छकारमं छिद्रं श्लक्ष्णर्जुगुलिकामुखम् ऊनेब्दे पञ्च पूर्णेऽस्मिन्ना सप्तभ्योऽङ्गुलानि षट् सप्तमे सप्ततान्यष्टौ द्वादशे षोडशे नव द्वादशैव परं विंशाद्वीक्ष्य वर्षान्तरेषु च वयोबलशरीराणि प्रमाणमभिवर्धयेत् स्वाङ्गुष्ठेन समं मूले स्थौलेनाग्रे कनिष्ठया पूर्णेब्दे अङ्गुलम् आदाय तदर्धार्ध प्रवर्धितं त्र्यङ्गुलं परमं छिद्रं मूलेऽग्रे वहते तु यत् मुद्गं माशङ्कलायं च क्लिन्नं कर्कन्धुकं क्रमात् मूलछिद्र प्रमाणेन प्रान्ते घटित कर्णिकं वर्त्याग्रे पिहितं मूले यथा स्वङ्गुलान्तरं कर्णिकाद्वितयं नेत्रे कुर्यात्तत्र च योजयेत् अजावीमहिषादीनां वस्तिं सुमृदितं दृढं कषाय रक्तं निश्छिद्र ग्रन्थिगन्धशिरं तनुं ग्रथितं साधुसूत्रेण सुखसंस्थाप्य भेषजं वस्त्यभावें कपादं वा न्यसेद्वासु अथवा घनं निरूह मात्र प्रथमे प्रकुञ्चो वत्सरे परम् प्रकुञ्च वृद्धिः प्रत्यब्दं यावत् षट् प्रसृतास्ततः प्रसृतं वर्धये दूर्ध्वं द्वादशाष्टादशस्य तु आसप्ततेरिदं मानं दशैव प्रसृतः परं यथा यथं निरूहस्य पादो मात्रानुवासने आस्थाप्यं स्नेहितं स्विन्नं शुद्धं लब्धवलं पुनः अन्वासनाः विज्ञाय पूर्वमेवानुवासयेत् शीते वसन्ते च दिवा रात्रौ केचित् ततोऽन्यदा अभ्यक्तस्नातमुचितात्
पादहीनं हितं लघु अस्निग्धरुक्षमाशीतं सानुपानं द्रवादिच कृतचंक्रमणं मुक्त विन्मूत्र शयने सुखे नातुच्छेते न चोच्छीर्षे संविष्टं वाम पार्श्वतः संकोच दक्षिणं सक्ति प्रसार्य च ततो परम् अथास्य नेत्रं प्राणयेत् स्निग्धे स्निग्ध मुखं गुदे उच्छ्वास्य बस्तेर्वदने बद्धे हस्तं अकंपयन् पृष्ठवंशं प्रतीततो नाति द्रुत विलंबितं नाति वेगं न वा मंदं सकृदेव प्रपीडयेत् सावशेषं च कुर्वीत वायुः शेषे हि तिष्ठति दत्ते तु तान देहस्य पाणिना ताडयेत् स्विजौ तत्पाश्निभ्यां तथा शय्यां पादतश्च त्रिरुक्षिपेत् ततः प्रसारिताङ्गस्य सोपधानस्य पाश्निके आहन्यान्मुष्टिनाङ्गं च स्नेहेनाभ्यज्य मर्दयेत् वेदनार्थम् इति स्नेहो न हि शीघ्रं निवर्तते योज्यः शीघ्रं निवृत्तेऽन्या स्नेहो तिष्ठन्न कार्यकृत् दीप्ताग्निं त्वागत स्नेहं सायाह्ने भोजयेल्लघु निवृत्तिकालः परमस्त्रयो यामास्ततः परम् अहोरात्रम् उपेक्षेत परतः फलवर्तिभिः तीक्ष्णैर्वाबस्तिभिः कुर्यात् यत्नं स्नेहनिवृत्तये अतिरोक्षादनागच्छन् न चेजाड्यादिदोषकृत् उपेक्षेतैव हि ततो अध्युषितश्च निशाङ्पिवेत् प्रातर्नागरधान्याम्भः कोष्णं केवलमेव वा अन्वासये तृतीये अह्नि पञ्चमे वा पुनश्च तम् यथा वा स्नेहपक्तिः स्यात् अतो अत्युल्बणमारुतान् व्यायामनित्यान् दीप्ताग्निन् रुक्षाश्च प्रतिवासरम् इति स्नेहे स्त्रिचतुरैः स्निग्धे स्रोतो विशुद्धये निरूहं शोधनं युञ्जात् अस्निग्धे स्नेहनं तनोः पञ्चमे अथ तृतीये वा दिवसे साधके शुभे मध्याह्ने किञ्चिदावृत्ते प्रयुक्ते बलिमङ्गले अभ्यक्तस्वेदितोत्सृष्ट मलं नाति बुभुक्षितम् अवेक्ष्य पुरुषं दोष भेषजादिनि चादरात् बस्तिं प्रकल्पयेद्वैद्य सद्विद्ये बहुभिः सह क्वाथ यद्विंशति फलं द्रव्यस्याष्टौ फलानि च ततः क्वाथ चतुर्थांशं स्नेहं वाते प्रकल्पयेत् पित्ते स्वस्थे च षष्ठांशम् अष्टमांशं कफेधिके सर्वत्र चाष्टमं भागं कल्काद्भवति वा यथा नात्यच्छ सान्द्रता बस्तेः फलमात्रं गुडस्य च मधुपट्वादिशेषं च युक्त्या सर्वं तदेकतः उष्णाम्बुकुम्भिबाष्पेण तप्तं खज समाहतम् प्रक्षिप्य वस्तौ प्रणयेत् पायो नात्युष्णशीतलं नातिस्निग्धं न वा रुक्षं नाति तीक्ष्णं न वा मृदु नात्यच्छ सान्द्रं नो नाति मात्रं नापटु नाति च लवणं तद्वदम्लं च पठन्त्यन्ये तु तद्विदः मात्रां त्रिपलिकां कुर्यात्
Snehamakshikayoho prithak Karshardhang manimanthasya Swasthe kalkapaladvayam Sarvadravanam sheshanam Palani dashakalpayet Makshikam lavanam snehang Kalkam kvatham iti kramat Avapeta niruhanam Esha sanyojane vidhi Uttano datta matretu Niruhe tanmana bhavet Kritopadhanah sanjata Vegas chotkatakah srijet Agatau paramah kalo Muhurto mrityave param Tatranulomikam sneha Kshāramutrām lakalpitam Tvaritam snigdhatikshnoshnam Vastim manyam prapidayet Vidadhyatphalavartingva Svedanotrasanadicha Swayam eva nivrittetu Dvitiyo vastirishyate Tritiyo api chaturtho api Yavat vasu nirudhata Virikta vachya yogadin Vityat yogetu bhojayet Koshne navarina snatam Tanudhan varasodhanam Vikaraye nirudhasya Bhavanti prachaler malaihi Te sukhoshnambu siktasya Yanti bhukta vatah shamam Atha vatarditam bhuyah Satya evanu vasayet Samyaghinati yogasya Tasya syuhusneha pitavat Kinchit kalam sthito yascha Sapurisho nivartate Sanulomanilah sneha Stat siddham manuvasanam Ekam trinva balasetu Sneha bastin prakalpayet Panchavasaptava pitte Navekadashavanile Punastatopya yugmastu Punarasthapanam tatah Kapha pitta nileshvannam Yushakshira rasaihi kramat Vatagnoshadha nishkvatha Trivrita saindha veryutah Vastireko nilesnigdhah Swadam loshno rasanvitah Nyagrodhadi gana kvatha Padmakadisitayuto Pitte swadu himo sajya Kshirekshura samakshiko Aragvadhadi nishkvatha Vatsakadi yutastrayah Rukshah sakshodrago mutrat Tikshnoshna katukah kafe Trayaste sannipatepi Doshan granti yatah kramat Tribhyah parang basti mato Nichantyanye chikitsakah Nahi dosha chaturthosti Punardiyetayam prati Utkleshanam shuddhikaram Toshanam shamanam kramat Tridheiva kalpayet bastim Ityanye api prachakshate Doshoshadhadi balatah Sarvametat pramanayet Samyam nirudhalingam tu Nasambhavya nivartayet Praksneha ekah panchante Dvadashasthapanani cha Sanvasanani karmevam Vastayastrinshadiritah Kalah panchadashaikotra Praksnehonte trayastatha Shatpanchabastayantaritah Yogoshtau vastayotratu Trayo niruhah snehascha Snehavadyantayorubhu Snehabastingniruhamva
नैकमेवातिशीलयेत् उत्क्लेशाग्निवधौ स्नेहान् निरूहान् मरुतो भयम् तस्मान् निरूढः स्नेह्यः स्यात् निरूह्यश्चानुवासितः स्नेहशोधनयुक्त्यैवं वस्ति कर्म त्रिदोषजित् ह्रस्वया स्नेहपानस्य मात्रया योजितः समः मात्रवस्तिः स्मृतः स्नेहः शीलनीयः सदा च सः बालवृद्धात्वभारस्त्री व्यायामासक्तचिन्तकैः वातभग्ना बलाल्पाग्नी नृपेश्वर सुखात्मभिः दोषघ्नो निष्परिहारो बल्यः श्रिष्टमलः सुखः वस्तौ रोगेषु नारीणां योनिगर्भाशयेषु च द्वित्रास्थापनशुद्धेभ्यो विदद्याद्वस्तिमुत्तरम् आतुराङ्गुलमानेन तन्नेत्रं द्वादशाङ्गुलम् वृत्तं गोपुच्छवन्मूलम् अध्ययोः कृतकर्णिकम् सिद्धार्थकप्रवेशाग्रं श्लक्ष्णं हेमादिसम्भवम् कुन्दाश्वमारसूमनः पुष्पवृन्तोपमं दृढम् तस्य वस्तिर्मृदुलघुर्मात्रा शुक्तिर्विकल्प्य वा अथ स्नाताशितस्यास्य स्नेहवस्तिविधानतः ऋजुः सुखोपविष्टस्य पीठे जानु समे मृदौ हृष्टे मेढ्रे स्थिते चर्जौ शनैः स्रोतो विशुद्धये सूक्ष्मांशलाकां प्रणयेत् तया शुद्धेऽनुसेवनी आमेहनान्तं नेत्रं च निष्कम्पङ्गुदवत्ततः पीडितेऽन्तर्गते स्नेहे स्नेहवस्तिक्रमोहितः वस्तिननेन विधिना तत्यात्रिञ्चतुरोऽपि वा अनुवासनवच्छेषं सर्वमेवास्य चिन्तयेत् स्त्रीणामार्तवकाले तु योनिगृह्णात्यपावृतेः विदधीत तदा तस्मात् अनृतावपि चात्यये योनिविभ्रंशशूलेषु योनिव्यापद्य सृक्तरे नेत्रं दशाङ्गुलं मुद्ग प्रवेशं चतुरङ्गुलम् अपत्यमार्गे योज्यं स्याद् द्व्यङ्गुलं मूत्रवर्त्मनि मूत्रकृच्छ्रविकारेषु बलानां त्वेकमङ्गुलं प्रकुञ्चो मध्यमा मात्रा बलानां शुक्तिरेव तु उत्तानायः शयानायः सम्यक् सङ्कोच्य सक्थिनी ऊर्ध्वजान्वा स्त्रीचतुरान् अहोरात्रेण योजयेत् वस्तिं स्त्रीरात्रमेवं च स्नेहमात्रां विवर्धयन् त्र्यहम् एव च विश्रम्य प्रणीदध्यात् पुनस्त्रयं पक्षात् विरेको वमिते ततः पक्षात् निरूहणं सद्यो निरूढश्चान्वास्यः सप्तरात्राद्विरेचितः यथा कुसुम्भादियुतात् तोया द्रागं हरित्पटः तथा द्रवीकृतात् देहात् वस्तिर्निर्हरते मलान् शाखागतः कोष्ठगताश्च रोगा मर्मोर्ध्व सर्वावयवाङ्गजाश्च ये सन्ति तेषां न तु कश्चिदन्यो वायोः परं जन्मनि हेतुरस्ति विश्लेष्मपित्तादिमलोच्चयानां विक्षेपसंहारकरः स यस्मात् तस्यातिवृद्धस्य शमाय नान्यत् वस्तिर्विनाभे स जम् अस्ति किञ्चित्
तस्माच्चिकित्साध इति प्रदिष्टः कृत्स्नाचिकित्सापि च वस्तिरेकैः तथा निजागन्तु विकारकारी रक्तौषधत्वेन शिराव्यधोऽपि इति श्रीवैद्यपतिसिंहगुप्तसुनो श्रीमद्वाग्भट्विरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने वस्तिविधिर्नामे 21 तमोऽध्यायः।